गणेशपुराणं क्रीडाखण्ड षष्टितमोऽध्यायः। विनायक नरान्तकोर्युद्धम्। क उवाच ततो नरान्तको दृष्ट्वा विनायकविचेष्टितं मेधया तर्कयामास दृष्टमस्याद्भुतं महत्। काशीराजे धृते तेन निर्मितः कालपूरुषः अखिलवाहिनी तेन भक्षिता मम सर्वशः। अमात्यपुत्रसहितो राजा सा उदरं गतः अव्यङ्गी बहिराणीतो दर्शि विश्वं नृपस्यः। अस्माद्भुक्तिश्च मुक्तिश्च भविता मे न संशयः। तस्मादेनं हनिष्यामि मामयं वा हनिष्यति। इत्येवं निश्चयं कृत्वा प्रोवाच स विनायकं। दैत्यवाच ऐन्द्रजालिकविद्येयं दर्शिता त्वया नाहं बिभेमि तस्यास्तु मायावी च नरान्तकः। यस्य निःश्वसितेनापि निपतन्ते महाद्रयः। भ्रूक्षेपमात्रेण च मे ब्रह्माण्डं कम्पते भृशं। यस्य हस्ततलघातात् भूगोलोऽपि द्विधा भवेत्। तेन त्वं बालरूपः सन् कथं युद्धं करिष्यसि। यो व्याघ्रसम्मुखं गच्छेत् स कथं सुखमेष्यति। क उवाच इति ब्राह्मीं समाकर्ण्य नरान्तकसमीरितम्। अब्रवीत् परमात्मा स बालरूपी विनायकः। विनायक उवाच किमर्थं बल्घसे मूढ यदा ते पृतनाखिल। भक्षिता क्व गता शक्तिर्यदर्थं कथ्यते मुहुः। शूरा शौर्यं दर्शयन्ति न गां परबलारुजाम्। वृश्चिकेनाल्पकायेन मृगेन्द्रो हन्यते क्षणात्। अल्पेन हि प्रदीपेन नश्यते प्रबलं तमः। यस्य सन्निहितो मृत्युः सन्निपातात् स लीयते। अल्पेन मृणीनामत्तं मातङ्गी नियम्यते। क उवाच इति श्रुत्वा तु वाक्यानि देवप्रोक्तानि दैत्यराट्। चकम्पे पराया भीत्या जगर्ज घनवदृढम्। भीषयन् रोदयन् रावैः कम्पयन् भूमिमण्डलम्। अधावत् परमावेशो हन्तु कामो विनायकम्। यथा पतङ्गोऽदिपार्चिं हन्तुं याति त्वरान्वितः। त्रिवक्रां भ्रुक्कोटिं बद्ध्वा वमन्नास्येन पावकम्। तं तथा यान्तमालोक्य काशीराजो निजं धनुः। सज्जीचकार सहसा कर्णमाक्रष्य सायकम्। उवाच साम्ना दैत्यं तं निर्लज्जं बद्धमूर्छितं। मा जीवं त्यज दैत्येन्द्र जीवन् भद्राणि पश्यसि। परावृत्त
दैत्य प्रयाहि त्वं नो चेन्मृत्युं प्रयास्यसि कवच इति तद्वाक्यमाकर्ण्य प्राह दैत्योरुषाज्वलन् नरान्तकेति मे नाम त्वादृशानां हि भक्षणात् इदानीं शरणं याहि यदि जीवितुमिच्छसि पुनर्नृप ब्रवीत् वाक्यं मुमूर्षुं तं नरान्तकम् विनाशसमये मूढ विपरीतमतिर्भवेत् मित्राणि शत्रुतां यान्ति विपरीतेऽप्यनेहसि त्वयाप्याचरितं पापं वरगर्वादनेकशः वरस्यैव प्रभावेण न वजं गणितं त्वया इदानीमवतीर्णोऽयं त्वदृशानां वधाय च कश्यपस्यात्मजो भारं हर्तुं भूमि गतं दृढम् अरपुण्यं च शिथिलं जातं ते पापसञ्चयात् भारते मेवमाश्रित्य च कम्पे हृदि दैत्यराट् धावयित्वा नृपकरात् जगृहे सशरं धनुः बलाच्चिक्षेप भूमौ तच्छतधा च व्यशीर्यत आहनन्मुष्टिघातेन तं नृपं स नरान्तकः पतितः स धरापृष्ठे वज्राहत इवाचलः दृष्ट्वा विनायको धावत् शृणिहस्तो महाबलः गर्जयन् गगनं सर्वं दिशश्च विदिशस्वनैः चकम्पे पृथिवी सर्वां दिश प्रज्वलित इव तेजसा परशोस्तस्य सर्वदृष्टिहरेण च तेनाहनात् दैत्यशिरो यथेन्द्रो गिरिमुत्कटम् तताहतो दैत्यराजो निपपात महीतले मूर्च्छनामतिं प्राप्तो मर्मभिन्नो यथाश्मणाम् उदत्तिष्ठत् क्षणाद्दैत्यो हस्ताभ्यां पर्वताबुभो प्रगृह्य च प्रचिक्षेप विनायकजिघांसया शतधा चूर्णितौ तेन मुद्रापरशुघातिना मायया दैत्यराजोत नानारूपधरोऽभवत् यद्यद्रूपं चकाराशु तत्तद्रूपं विनायकः भग्नदर्पं चकाराशु तेन महासुरम् शस्त्राणि संवार्य ततास्त्रैरस्त्रसञ्चयम् ततस्तु मल्लयुद्धेन युयुधते परस्परम् चरणं चरणेनैव हस्तं हस्तेन जघ्नतुः जानुभ्यां जानुनि चोभौ पुष्पिता विव किंशुका वक्षस चैव वक्षश्च पेततोर्धरणीतले पुनरुत्थाय बलिनो कूर्पराभ्यां निजघ्नतुः पुनर्दैत्यो महादेवं स्मृत्वा वृक्षाणवासृजत् पृष्ठेन पृष्ठं धावन्तो ललाटेन ललाटकम् स्रवन्तौ रुधिरं च भो गुल्फाभ्यां गुल्फमेव च पर्वतांश सवृक्षांश विनायक जिघांसय
अप्राप्तानेव तान् सर्वान् चिच्छेद स विनायकः पद्मपाशाङ्कुशघातैः परशोर्दृढकर्मणां तस्यां निवारितायां तु दैत्यो मुच्यत्तथा पराम् वृष्टिमन्यां तथा चान्यां निरस्तां वीक्ष्य चापरां काशीराजो ययोदोरं मृतं ज्ञात्वा विनायकम् विनायकोऽपि संक्लेशात् हृदि चिन्तामथकरोत् असंख्यातबलो दैत्यो जयोपायो न दृश्यते कदा देवा स्वनिलयं प्राप्स्यन्ति निहतारयः नरान्तकोऽपि सञ्जातो देवानामप्ययान्तकः एवं चित्ते चिन्तयति वारं वारं विनातके तूणेषु पतिता बाणाः कालदण्डोपमदृढाः पिनाकोष्ठापदमयः पुरस्तस्येपपातः शोभयं स्तेजसा स्वेन दिशश्च विदिशोऽपि च कार्मुकं तु स्फुरत्कान्ति दृष्ट्वा सर्वं जहर्षसः मेने जितं तं च दैत्यं सिद्धं च देवकाङ्क्षितम् जग्राह बाणान् कोदण्डं कृत्वा क्ष्वेडितमुच्चकैः पिनाकं तोलयामास सज्जं चक्रे धनुस्तदा पृथिव्या जानुनि स्थाप्य तूणौछोभयतस्ततः तद्धनुशब्दमाकर्ण्य चकम्पे भुवनत्रयम् सव्यदक्षिणहस्ताभ्यामाकृष्य सायकद्वयम् मुमोच दैत्यमालक्ष्य मुञ्चन्नग्निकणान्मुहुः पपात दैत्यभुजयोरकस्मात् सायकद्वयम् पपात दैत्यभुजयोरकस्मात् सायकद्वयम् गर्जत्प्रकाशयद्व्योम संहरज्जीव सञ्चयान् उल्कैव पातयामास भुजौ वृक्षाविभास्यत यथेन्द्रो वज्रघातेन पर्वतस्येव सानुनी नरान्तकद्वारदेशे महानकोपतत्करः अपरस्तत्पितुर्द्वारे चूर्णयन्यानि सञ्चयान् अन्यावास्तां करोतस्य ददर्श च विनायकः अभ्यधावत् पुनर्दैत्यो व्यादितास्य इवान्तकः हस्ताभ्यां तत्र पादाभ्यां चिक्षेप पादपान् बहून् द्रुमाणां च महावृष्टिं प्रक्षिपत्स विनायके अन्धकारं महच्चासीन्न प्राज्ञायत किञ्चन ततो ब्रवीत् दैत्यराजं दृष्ट्वा वीर्यं विनायकः ततो ब्रवीत् दैत्यराजं दृष्ट्वा वीर्यं विनायकः इति श्रीगणेशपुराणे क्रीडाखण्डे 6तमोऽध्यायः।